स्वस्ति वाचनं श्रीगणेशाय नमः। हरिः ओं मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धिष्ण्या जुवं मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनाम् पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो वयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ओं मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे
देवानां भद्रा सुमतिर्यजूयतां देवानागुङ्रातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनाः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवं मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता युर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुङ्रातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे
तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्मा अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनाम् पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ओं मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्मा अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः
तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसे हूमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्तिदेवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुङ्रातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसे हूमहे वयं मा
पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनाम् पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखताजुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ओं मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्तताम् देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्मा अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु
पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता युर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः
स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसे महि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखताजुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखताजुर्गन्तोः
अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः
वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः वशुभ्यः सुशान्तिर्भवतु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुङ्रातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः शामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु
शन्नः कुरु प्रजाभ्यो वयन्नः वशुभ्यः सुशान्तिर्भवतु। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं ॐ सुशान्तिर्भवतु। श्रीगणेशाय नमः। हरिः ॐ मा आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवानागुंरातिरभिनो निवर्ततां मां देवानागुंसख्यमुपसेदिमा वयं देवाना आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम्माम् अर्जमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवम्मा तमीशानं जगतस्तस्थु खसपतिं धियं जिन्वमवसेहुमहे वयं मा पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृखदस्वा मरुतः प्रश्निमातरः शुभं यावानो विदथे खुजगमयः अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नश्चकरा जरसं तनूनां पुतरासो जत्र पितरो भवन्ति मानो मध्यारीरिखता जुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्मा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो वयन्नः वशुभ्यः सुशान्तिर्भवतु। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम
आहमजानि गर्भधमा त्वमजासि गर्भधम्मा अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सशस्त्यस्वकः सुभद्रिकां कां पीलवासिनीं मा ॐ सुशान्तिर्भवतु।